चोदना शब्देन च प्रवर्तकं निवर्तकं च वाक्यम् उच्यते। चोदना लक्षणार्थो धर्मः। चोदना लक्षणत्वं चोदना प्रमाणकत्वं। चोदना प्रमाणकत्वमात्रं न लक्षणम् अपितु अर्थत्वमपि लक्षणम्। अर्थत्वं नाम श्रेयस्करत्वम् इति इत्युक्तम्। अत्र इदानीं चोदनालक्षणत्वमात्रं यदि धर्मलक्षणं भवति तदा दोषः उच्यते। चोदना शब्देन किम् उच्यते? प्रवर्तकं निवर्तकं च वाक्यम् उच्यते। ज्योतिष्टोमेन यजेत इति चोदकं भवति वाक्यं। तथैव नकलञ्जं भक्षयेत् इत्यपि चोदकवाक्यं भवति। ततश्च निषेधवाक्यैः न हिंस्यादित्यादिभिः अनर्थत्वेन लक्ष्यमाणानां हिंसादीनामपि धर्मत्वं स्यात्। हिंसादीनामपि धर्मत्वं भविष्यति। न हिंस्यात् इति वाक्यं वर्तते। तेन वाक्येन हिंसा अनर्थत्वेन लक्षिता नाम बोधिता। अनर्थत्वेन बोधिता या हिंसा तस्याः अपि धर्मत्वं स्यात् इति प्रश्नः। तद्व्यावृत्त्यर्थं धर्मलक्षणे अर्थपदं कथितं। तेन किं भवति? यः पदार्थः चोदनालक्षणः अथ च अर्थः स एव धर्मः इति भवति। अत्र कश्चन विशेषः। अर्थरूपेण प्रवर्तकवाक्यैः यत् लक्ष्यते बोध्यते इति। चोदनालक्षणः अर्थः इति दलद्वयं यद्यपि अस्ति तथापि अर्थत्वेन रूपेण चोदना प्रमाणकत्वं विवक्षितं। नाम यः पदार्थः श्रेयस्साधनम् इति चोदनया बोध्यते स एव धर्मः। किमर्थं तथा वक्तव्यम् इति चेत् हिंसादिः अपि कदाचित् अर्थः भवितुमर्हति। अर्थो नाम श्रेयस्साधनं। पुरुषस्य कस्यचित् श्रेयसः साधनं हिंसा भवति इति मन्यताम्। हिंसायां चोदना प्रमाणकत्वमपि वर्तते। न हिंस्यात् सर्वभूतानि इत्यत्र हिंसा प्रतियोगित्वेन चोदना प्रमाणिका वर्तते। त्यक्तव्यत्वेन शास्त्रेण उक्ता वर्तते। एवञ्च चोदना प्रमाणकत्वमपि वर्तते, अर्थत्वमपि वर्तते इति कश्चित् ब्रूयात्। अतः उच्यते अर्थत्वेन चोदना लक्षणत्वं। नाम हिंसा अर्थत्वेन चोदना प्रमाणिका नास्ति। न हि चोदना हिंसा अर्थः इति बोधयति। भाष्ये च शेनादिग्रहणं तत्साध्य हिंसादि लक्षणार्थं। भाष्यकारेण शेनेन अभिचरन् यजेत इति विहितः यः शेनयागः सः शेनयागः अर्थपदेन वारितः। तत्र प्रश्नः शेनयागस्तु कथं हिंसा भवति इति। तत्र उच्यते भाष्ये शेनादिग्रहणं शेनसाध्य हिंसा लक्षणार्थं हिंसा बोधनार्थं। यतः शेनः यागः इषुः वज्रः इत्यादि यागाः सन्ति। ते अभिचारयागाः। ते यागाः स्वतः हिंसारूपाः न भवन्ति। तैः यागैः वधः भवति शत्रोः। तदेव उक्तं भाष्यकारेण उपरिष्टा हिंसा हि सा च प्रतिषिद्धा। नाम हिंसा हि प्रतिषिद्धा इति कथनेन शेनसाध्य हिंसा हि प्रतिषिध्यते इति। तत्र वार्तिकमपि वर्तते। हिंसा हि फलमेतेषां भिन्ना तेभ्यः स्वरूपतः सा हि प्राणवियोगात्मा शेनस्तत्र असिवत् पृथक् इति। तत्र असिना कश्चन छिनत्ति। छेदनमेव हिंसा। असिः न हिंसा। असिर्नाम खड्गम्। असिना कश्चन छिनत्ति। असिः न हिंसा, छेदनमेव हिंसा। तदेव अत्र वार्तिककारेण उच्यते हिंसा हि फलम् एतेषां भिन्ना तेभ्यः स्वरूपतः। तेभ्यः शेनादिभ्यः फलं हिंसा पृथक् भवति। सा हि प्राणवियोगात्मा
सा हिंसा प्राणवियोग स्वरूपा भवति शेनस्तत्र असिवत् पृथक् शेनः तत्र असिवत् भवति इत्युक्तं केचित् लक्षणां परिहरन्तः शेनादिस्वरूपमेव अर्थपदस्य व्यावर्त्यं मन्यन्ते केचन शेनपदेन शेनसाध्या लक्षणा वक्तव्या इति आशयः यः उक्तः तम् आशयं खण्डयन्ति भाष्ये शेन शब्दः उक्तः वर्तते तत्र भाष्यस्थ शेन शब्दस्य शेन साध्या हिंसा अर्थः इत्युक्तं तर्हि लक्षणया तद्वक्तव्यम् इमां लक्षणां परिहरन्तः प्राभाकर एकदेशिनः शेनादि स्वरूपमेव अर्थशब्देन तत्र व्यावर्त्यं वर्तते इति वदन्ति तेषामेव नैव शेनादयः कर्तव्या विज्ञायन्ते इति विधेयत्व निराकरणेन प्रतिषेध विषयत्व समर्थना इति तत्र तन्मतम् उपपादयति ग्रन्थकारः नैव शेनादयः कर्तव्याः विज्ञायन्ते इति भाष्यम् शेनादयः कर्तव्याः नैव विज्ञायन्ते इति भाष्यकारः वदति तर्हि शेनादयः अनर्थः स्वरूपेण इति किल भवति नैव शेनादयः कर्तव्याः विज्ञायन्ते इति शेनादीनां विधेयत्व निराकरणेन शेनादयः प्रतिषेध विषयाः इति लभ्यते कथं पुनस्तेषां विधेयत्वं निराक्रियते अत्र प्रश्नः शेनादीनां विधेयत्वं कथं निराक्रियते तत्र वदति पूर्वपक्षी शेनेन अभिचरन् यजेत इति वर्तते तत्र नास्ति परन्तु लिङ् वर्तते तर्हि शेनादयः कर्तव्यत्वेन किल ज्ञायन्ते इति हि भवतां प्रश्नः तत्र इदं पूर्वपक्षिणाम् अभिप्रायः स्वसिद्धि अन्यथानोपत्या यस्य अनुष्ठानम् आक्षिपति तद्विधेयं भवति नियोगः इति उच्यते नियोगस्य सिद्धिः कदा भवति यागः क्रियते चेदेव भवति विधेयं नाम किं यस्य स्वसिद्धि अन्यथानोपत्या अनुष्ठानम् आक्षिपति विधिः स्वं नाम विधिः विधिः स्वसिद्धि अन्यथानोपत्या नियोगम् आक्षिपति क्षन्तव्यम् विधिः स्वसिद्धि अन्यथानोपत्या अनुष्ठानम् आक्षिपति यस्य अनुष्ठानम् आक्षिपति तद्विधेयं भवति सोमेन यजेत इति वाक्यमस्ति तत्र सोमयागः विधेयः अयं विधिः स्वसिद्धि अन्यथानुपत्या सोमयागस्य अनुष्ठानम् आक्षिपति सोमयागो नानुष्ठीयते चेत् अयं विधिः न सिद्धो भवति इति काम्येषु च कर्मसु काम्यकर्माणि भवन्ति किल तत्र कामनावशादेव प्रवृत्तिः भवति ततएव विधिः सिद्ध्यन् अन्यथा अनुपत्यभावात् न स्वयं अनुष्ठानम् आक्षिपति यजेत स्वर्गकामः इति विधिरस्ति तत्र यागः काम्यकर्म तत्र कामनावशात् जनः प्रवर्तते कामनावशादेव जनस्य प्रवृत्तिर्भवति विधिस्तावत् अन्यथानुपत्तिं तत्र न प्राप्नोति यतः कामनावशादेव जनस्य प्रवृत्तिर्भवति चेत् विधिः सार्थको भवति विधिः प्रवृत्तिम् अपेक्षते कामनावशात् जायमानां प्रवृत्तिम् अपेक्ष्य विधिः चरितार्थः भवति स्वयं अन्यथानुपत्त्यभावात् अनुष्ठानं न आक्षिपति कामनावशादेव प्रवृत्तिर्भवति
अनुष्ठान आक्षेपकत्वं विधेः तत्र नास्ति। यत्र कामना नास्ति विधिरस्ति तत्र विधेः सार्थक्यार्थं किं कर्तव्यं? विधेः सार्थक्यार्थम् अनुष्ठानस्य आक्षेपः कर्तव्यः एवं किल? ननु कर्तव्यता बोधनमेव प्रवर्तनम् इति अनन्तरं सिद्धान्ती पृच्छति। आचार्य तर्हि काम्येषु स्तरेषु अत्र लिङ्गादीनां प्रयोजनमेव नास्ति इति उच्यते वा? प्रयोजनं नास्ति इति न। यस्य कामना वर्तते तं प्रति विधिः प्रवर्तकः। अनुष्ठानं तावत् विधिना भवति, क्षन्तव्यम्। अनुष्ठानं तावत् कामनया भवति, विधिस्तावत् कामनायां सत्याम् इदं कार्यं कुरु इति वदति, कामनावशात् सः करोति। नाम साक्षात् प्रवर्तकत्वं कामनाया एव पूर्वपक्षिणः मतं। विधिस्तावत् तं साध्य साधन भावं बोधयति इति। किम् अत्र वक्तुम् इच्छति? किम् अत्र वक्तुम् इच्छति? शेनादीनां स्वतः अनर्थत्वं, तज्जन्य हिंसायाः अनर्थत्वं न। शेनादीनां वारणार्थमेव अर्थपदग्रहणम् इति उपपादयितुम् अयं वदति। तत्र वदति प्रवर्तकत्वं नाम किं भवता उक्तं? काम्यस्थले कामनैव प्रवर्तिका, विधेः प्रवर्तकत्वं साक्षात् नास्ति इति भवता उक्तं। तत् सिद्धान्ती खण्डयति। भोः, प्रवर्तनं नाम किं? कर्तव्यत्वबोधनं। लिङ् कर्तव्यता वचनः, लिङ् कर्तव्यत्वं ज्ञायते। कर्तव्यत्वञ्च वेदे यागस्य लिङ्गैव बोधिता। वेदे यागस्य शेनयागस्य कर्तव्यत्वं लिङ्गैव बोधिता। कथम् अविधेयत्वम् इति सिद्धान्ती पृच्छति। कामनया प्रवृत्तिः इति तु सत्यं, परन्तु प्रवर्तकः विधिः इति किल वयं वदामः। वेदस्थले विधिः प्रवर्तकः, विधिनैव अयं प्रवर्तते इति किल उच्यते। कर्तव्यत्वं तावत् वेदे लिङ्गैव बोध्यते। एवञ्च अविधेयत्वं कथं? काम्यस्य अविधेयत्वं कथं? सत्यं तत् पूर्वपक्षी वदति, यागस्य कर्तव्यता लिङ्ग नाभिधीयते, स्वार्थस्य कर्तव्यतां लिङ् अभिधत्ते। तत्र स्वार्थस्य कर्तव्यतां लिङ् अभिधत्ते। प्राभाकरमतमिदं। यागः कर्तव्यः इति लिङ् नाभिधत्ते, किन्तु स्वार्थस्य लिङ्गर्थस्य कर्तव्यतां लिङ् अभिधत्ते। लिङ्गर्थः भवति अपूर्वं कार्यं, तस्य कर्तव्यत्वं लिङ् अभिधत्ते। यागस्तावत् कार्यस्य विषयः, करणञ्च। पश्यन्तु, यागविषयकं कार्यं, यागविषयकं कार्यं, यागकरणकं कार्यं। तत्र कार्यस्य कथं यागविषयकत्वम् इति चेत्, कार्यं नाम कृतिसाध्यं। तत्र यागः तावत् करणं, यागकरणकं कार्यं, यागविषयकं कार्यं। कार्यं नाम कृतिसाध्यं, कृतेः सविषयकत्वात् यागविषयककृतिसाध्यम् इति। अनेन किं तत्र उक्तमस्ति? यागः तस्य विषयः, करणञ्च। सोऽयं कर्तव्यतात्मा नियोगार्थः, अन्यथानोपत्य स्वविषयस्य कर्तव्यतां बोधयन् अनुष्ठापकः इत्युच्यते। तत्र कर्तव्यतात्मा नियोगार्थः, नियोगरूपः यः अर्थः अपूर्वं कर्तव्यतात्मा, कर्तव्य स्वरूपः भवति नियोगः। अन्यथानुपत्य अपूर्वं कर्तव्यं, कार्यं कर्तव्यम् इत्युक्तौ, कार्यं कर्तव्यम् इत्युक्तौ अपूर्वम् अन्यथानुपत्य यागादेः अनुष्ठानम् आक्षिपति। अतः यागादीनां विधेयत्वं नास्ति। मया पूर्वमेव उक्तं, स्वात्मसिद्ध्यनुकूलस्य नियोज्यस्य प्रसिद्धये कुर्वत् स्वर्गादिकमपि प्रधानं कार्यमेव नः। तत्र किं करोति? अपूर्वं
स्वस्य सिद्ध्यर्थम अपूर्वम स्वस्य सिद्ध्यर्थम नियोज्यस्य प्रसिद्धिम अपेक्षते। कश्चन कर्ता अपेक्षितः, कश्चन कर्ता अपेक्षितः, कश्चन कर्ता नास्ति चेत् नियोगः न भविष्यति। तदर्थं किं करोति? पश्यतु, अनेन नियोगेन अपूर्वेण स्वर्गो भवति, अनेन नियोगेन अपूर्वेण स्वर्गो भवति इति प्रदर्शयति। ओह, स्वर्गः भवति वा? तर्हि तु अहं इदम् अपूर्वं साधयामि। कथं साधयति? यागेन साधयति। यागविषयककृतिसाध्यं हि अपूर्वम्। एवञ्च तत्र किं भवति? कर्तव्यतात्मा नियोगार्थः अन्यथानुपत्या स्वविषयस्य कर्तव्यतां बोधयन् अनुष्ठापकः। तर्हि अनुष्ठापकं किम्? अपूर्वम्। अनुष्ठापकं किम्? अपूर्वम्। अपूर्वं नियोगत्वेन रूपेण अनुष्ठापकं भवति, कार्यत्वेन रूपेण यागविषयकं भवति। अपूर्वस्य आकाराः सन्ति। अपूर्वत्वेन रूपेण पूर्वम् अज्ञातं भवति कार्यम्। एकमेव कार्यम् अपूर्वं कार्यं नियोगः इत्युच्यते। अपूर्वं नाम किम् इति चेत् प्रकृतवाक्यार्थज्ञानात् पूर्वम् अज्ञातत्वम् अपूर्वत्वं भवति। कार्यत्वं भवति यागविषयककृतिसाध्यत्वात् कार्यत्वं भवति। अन्यदपि भवति नियोगत्वम्। अनुष्ठापकत्वात् नियोगः। अनुष्ठापकत्वात् इदमेव अपूर्वं नियोगः इति उच्यते। असति च विधेयत्वे आचार्य अत्र तर्हि विधिः अपूर्वस्य कर्तव्यत्वं बोधयति, अपूर्वन्तु तत् यागं विना अनुपपद्यमान इति कृत्वा यागम् आक्षिपति इति वक्तव्यं वा? तथा नास्ति। अपूर्वं नाक्षिपति इति मया नोच्यते। तत्र अपूर्वं तु विधिना एव लभ्यते। नियोगं बोध्यते, स च नियोगः यागानुष्ठानं विना न भवति इति। अपूर्वस्य कार्यम् इति नाम। अपूर्वस्य कार्यम् इति नाम। कार्यं नाम कृतिसाध्यम्। अपूर्वं कृतिसाध्यं कदा भवति? यागः अनुष्ठीयते चेदेव भवति। यागविषयककृतिसाध्यम् अपूर्वम्। अतः अपूर्वस्य कार्यत्वसिद्ध्यर्थं यागानुष्ठानं कर्तव्यम् इति। नाम तेषां मते अपूर्वमेव विधेयं, न यागः इति। अत्र समापयति। पश्यतु, असति च विधेयत्वे तेषां निषेधविषयत्वाद् अनर्थत्वं। तर्हि शेनादीनां विधेयत्वं यदि न भवति, शेनादीनां विधेयत्वं यदि न भवति, तर्हि निषेधविषयत्वं भवति, अनर्थत्वं भवति। तद्व्यावृत्त्यर्थम् अर्थपदम् इति। इदमेव स्वारस्यम्। अन्तिमपङ्क्तिः सावधानं द्रष्टव्या। प्राभाकराः किम् उक्तवन्तः? शेनादीनां वारणं कर्तव्यम् इत्युक्तवन्तः अर्थपदेन। इदानीं शेनादीनां रागादेव अनुष्ठानं सिद्ध्यति इति कृत्वा न नियोगः तेषाम् अनुष्ठापकः। अतः शेनादीनां विधेयत्वं नास्ति। शेनादीनां विधेयत्वं नास्ति चेत् निषेधविषयत्वम् आगच्छति, अनर्थत्वं भवति। तद्व्यावृत्त्यर्थम् अर्थपदम् इत्युक्तम्। अत्र पृच्छति, तत्र इदं वक्तव्यं, कस्मिन् अंशे तेषां व्यावृत्तिः इति। शेनादीनां किं भवता व्यावर्त्यते? धर्मत्वं व्यावर्त्यते वा? धर्मत्वे इति चेत् न तत्स्वरूप अनभिधानात्। धर्मस्वरूपं तु अत्र नोक्तं किल? धर्मस्वरूप अनभिधानात् इति। धर्मस्वरूप अनभिधानात् नाम भवतां मते चोदनालक्षणोऽर्थो धर्मः इति सूत्रं धर्मस्वरूपप्रतिपादकं सूत्रं नास्ति। भवतां मते चोदनालक्षणोऽर्थो धर्म इति सूत्रं धर्मस्वरूप अभिधायकं नास्ति। तत्स्वरूप अनभिधानात्। इदं हि सूत्रं वेदार्थस्य कार्यत्वप्रतिपादनार्थम् इति हि ते प्रतिजानते, न कर्मस्वरूपलक्षणार्थं। कर्मस्वरूपं वक्तुम् इदं कर्मस्वरूपं धर्मस्वरूपम् उभयमेकमेव। कर्मस्वरूपं
तत्र प्रतिपादयितुम् इदं सूत्रं नास्ति तत्र वेदार्थः कार्यम् इति किल भवतां विवरणं तत्र पूर्वमेव अस्माभिरुक्तम् एवञ्च शेनादीनां धर्मत्वं मा प्रसाङ्क्षीत् इति अर्थपदेन शेनादयः व्यावर्त्यन्ते शेनादयः धर्मत्वात् व्यावर्त्यन्ते इति वक्तुं न शक्यते यतः धर्मलक्षणपरं सूत्रं भवतां मते इदं नास्ति अस्माकं मते भवति यदि परं कार्यत्वव्यावर्त्य स्यात् सा च अयुक्तेत्युक्तं प्राक् न तत्र न शेनादीनां तत्र कार्यत्वं व्यावर्त्यते इति चेत् तर्हि वेदार्थः कार्यम् इति भवति कार्यं वेदार्थः इति वा भवतु उभयतः अपि किं भवति सिद्धार्थस्य वेदार्थत्वं न स्यात् कार्यमेव वेदार्थः इति यदि भवान् वदति तर्हि सिद्धे प्रामाण्यं न स्यात् सिद्धे प्रामाण्यं न स्यात् तर्हि शेनादिवाक्यानां प्रामाण्यमेव न स्यात् अतः शेनादीनापि कार्यत्वं वक्तव्यं भवता कार्ये एव व्युत्पत्तिः इति भवतां मतं तर्हि शेनादीनां कार्यत्वं नास्ति चेत् शेनादीनां कार्यत्वं यदि नास्ति शेनादयः कार्यरूपाः न इत्युक्तौ एतेषां वाक्यानाम् अप्रामाण्यं स्यात् शेनादीनां कार्यत्वं स्वीक्रियते चेत् कथं तत्र शेनादीनां निवृत्तिः कर्तुं शक्यते अनेन सूत्रेण इत्यादिकं तत्र पूर्वमेव उक्तं भवतु वा वाक्यभेदाङ्गीकारेण धर्मलक्षणार्थमपि सूत्रं पूर्वम् एवम् उक्तं चोदनालक्षणः वेदार्थः अर्थो धर्मः इति वाक्यद्वयं भवतु चोदनालक्षणः वेदार्थः अर्थो धर्मः इति वाक्यद्वयं भवतु अनेन द्वितीयवाक्येन धर्मलक्षणपरमपि इदं सूत्रमिति ज्ञायते अनर्थस्य शेनस्य धर्मत्वम् अनेन वार्यते इति यदि भवान् वदति तथापि अनुपत्तिः का चोदनालक्षणं नाम कार्यं नाम अपूर्वं कार्यम् उद्दिश्य धर्मत्वम् उच्यते इति किल भवतां मतं तत्र शेनादि यागस्य प्रसक्तिरेव नास्ति कार्यं नाम अपूर्वस्य धर्मत्वम् उच्यते इति भवतां मतं तत्र शेनयागस्य अपूर्वत्वं नास्ति शेनयागस्तु न अपूर्वम् एवञ्च शेनयागस्य अपूर्वत्वाभावात् धर्मत्वापत्तिः इति कथनमेव अयुक्तं तत्र शेनादियागस्य कः प्रसंगः यद्व्यावृत्त्यर्थम् अर्थपदं स्यात् न हि ज्योतिष्ठोमादि यागस्यापि धर्मत्वमस्ति अपूर्वस्य धर्मत्वाभ्युपगमात् अत्र कश्चन प्रश्नः भवेत् पूर्वं किम् उक्तं कार्यं वेदार्थः इत्येव प्राभाकरमतम् इति अनुवादः कृतः इदानीं ग्रन्थकारः वदति अपूर्वं धर्मः इत्येव भवतां मतम् इति अनुवदति पूर्वापरविरोधः वर्तते किल अपूर्वं वेदार्थः इति मतं पूर्वं कुत्रापि नानूदितं तर्हि इदानीं ग्रन्थकारः वदति अपूर्वं वेदार्थः इति किल भवतां मतं शेनस्य कः प्रसङ्गः इति पृच्छति पूर्वम् अस्य सूत्रस्य अर्थवर्णनकाले कार्यं वेदार्थः कार्यम् अर्थः इति लभ्यते इति कथं तस्य विवरणं कथम् इति किं तत्र प्रश्नकरः चोदनालक्षणः अर्थः इति प्रथमं वाक्यम् एवं तथा च चोदनालक्षणं यस्य सः एव अर्थः भवति वेदोक्त एव अर्थो भवति तथा अर्थः नास्ति तथा अर्थः नास्ति भवतः एकवारं तत् पूर्वं यद् उक्तमस्ति तत् श्रोतव्यमस्ति तथा नोक्तमस्ति अहं वदामि तत्र तथा अस्माभिः नोक्तं पूर्वं
प्राभाकरमतस्य अनुवादप्रसङ्गे कार्यं वेदार्थः चोदनालक्षणशब्दस्य कार्यम् इत्यर्थः तत्र धर्मशब्दस्य वेदार्थः इत्यर्थः प्राभाकरमतरीत्या तर्हि कार्यं वेदार्थः तेन किं व्यावर्त्यते सिद्धं व्यावर्त्यते सिद्धस्य वेदार्थत्वं व्यावर्त्यते इति तैः प्रथमतः उक्तम् अनन्तरं कार्यं वेदार्थः इति उच्यते वा इति उच्यते चेत् कार्यसामान्यं वेदार्थः इति वक्तुं न शक्यते कार्यमेव वेदार्थः इत्यपि वक्तुं न शक्यते औपनिषदवाक्यानाम् अप्रामाण्यं स्यात् औपनिषदवाक्यानाम् अप्रामाण्यं स्यात् औपनिषदवाक्यानाम् अप्रामाण्यं स्यात् अथवा यः वेदार्थः सः कार्यं यः वेदार्थः सः कार्यम् इत्युच्यते वा इति पृष्टं तत्रापि दोषः उक्तः परन्तु इदानीं प्रश्नः तत्सर्वम् इदानीं मास्तु इदानीं प्रश्नः कः इति चेत् अपूर्वं वेदार्थः इति तैरुक्तम् अपूर्वस्य धर्मत्वम् उच्यते इति वः मतम् इति ग्रन्थकारः अनुवदति एवं रीत्या पूर्वं कुत्रापि नोक्तं किल इति प्रश्नः तत्र वदामि अपूर्वं नाम कार्यं कार्यं वेदार्थः इति पूर्वं कार्यं वेदार्थः इति पूर्वम् अनुदितं किल कार्यं वेदार्थः इति पूर्वम् उक्तं किल इदानीं कार्यं वेदार्थः इति वः मतम् इत्युक्तम् कार्यं वेदार्थः इत्यत्र वेदार्थ इति शब्दः वर्तते सः शब्दः धर्मस्य स्थाने वर्तते अथातो धर्मजिज्ञासा इत्यत्र धर्मशब्देन वेदार्थः उक्तः एवञ्च अपूर्वस्य धर्मत्वं भवता उक्तमिति अनुवादः समीचीनः एव तत्र वदति न हि ज्योतिष्टोमादि यागस्य अपि धर्मत्वमस्ति अपूर्वस्य धर्मत्व अभ्युपगमात् पूर्वम् एवं वाक्यमस्ति तथापि चोदनालक्षणपदेन कार्यात्मकम् अपूर्वम् उद्दिश्य तस्य धर्मत्वम् उच्यते इति वो मतम् तत्र शेनादि यागस्य कः प्रसङ्गः यद् व्यावृत्त्यर्थं शेनादि यागस्य व्यावृत्त्यर्थम् अर्थपदं सप्रयोजनं स्यात् न हि ज्योतिष्टोमादि यागस्यापि धर्मत्वमस्ति अपूर्वस्य धर्मत्व अभ्युपगमात् भवतां मते अपूर्वमेव धर्मः ज्योतिष्टोमादि यागोपि धर्मः नास्ति यदि भवान् शेनस्य धर्मत्वं व्यावर्तयति ज्योतिष्टोमस्यापि धर्मत्वं व्यावर्तनीयं यतः शेनस्य धर्मत्व प्रसक्तिरेव नास्ति शेनस्य धर्मत्व प्रसक्ति अभावे शेनयागस्य व्यावृत्त्यर्थं चोदनालक्षणः अर्थः इति अर्थपदम् इति वक्तुं न शक्यते इतः परं शेनादि अपूर्वस्यैव धर्मत्वम् अर्थपदेन व्यावर्त्यते इति पक्षः भाष्ये शेनादि शब्देन कर्म नामधेयेन तत्साध्यम् अपूर्वं लक्ष्यते इति पक्षः नाम शेन जन्यं यत् अपूर्वं तस्य धर्मत्वं व्यावर्त्यते इति वक्तव्यम् इति शङ्का तर्हि किं भवति भाष्ये नैव शेनादयः कर्तव्याः विज्ञायन्ते इत्यत्र शेनशब्दस्य शेनसाध्यम् अपूर्वम् इति लक्षणा त्वयापि कर्तव्या अस्माभिः शेनसाध्या हिंसा इत्युच्यते भवता शेनपदस्य शेनसाध्यम् अपूर्वम् इत्युच्यते इति यदि च अपूर्वमेव प्रत्युदाहरणम् अस्तु लक्षणा स्वीक्रियते इति चेत् तथापि निस्तारः नास्ति भाष्यं किम् अस्ति हिंसा हि सा च प्रतिषिद्धा इति हिंसा परमेव साक्षात् भाष्यं दृश्यते भवता किम् उच्यते
अर्थपदेन हिंसा न निवर्त्यते अर्थपदेन शेनजन्यम् अपूर्वं निवर्त्यते इति उच्यते तर्हि तस्य भाष्य अनुरोधः नास्ति तत्र शेनयागो वा तत्फलं वा हिंसा न तु अपूर्वं कथञ्चिदपि हिंसापदास्पदम् अपूर्वं तावत् कथञ्चिदपि हिंसा शब्देन वक्तुं न शक्यते अस्मिंश्च कल्पे कथं पुनरसौ अनर्थः कर्तव्यतया उपदिश्यते इति चोद्यं नैव शेनादयः कर्तव्याः विज्ञायन्ते इति च उत्तरम् अपूर्वविषयं स्यात् अपूर्वमेव निषिध्यते इति पक्षे कथं पुनः असौ अनर्थः कर्तव्यतया उपदिश्यते अयम् अनर्थः कथं कर्तव्यतया उपदिश्यते इति प्रश्नः भाष्ये समाधानं किम् तत्र हिंसाजन्यस्य अपूर्वस्य हिंसात्वं भवितुमर्हति खलु न भवति किल हिंसाजन्यस्य अपूर्वस्य हिंसात्वं भवति शेनयागस्तु न हिंसा किल ओहो शेनयागस्तु साधारणः कश्चन यागः एवम् कथं पुनः असौ अनर्थः कर्तव्यतया उपदिश्यते इति प्रश्नः समाधानं किं नैव शेनादयः कर्तव्याः विज्ञायन्ते इति न एव शेनजन्य अपूर्वं कर्तव्यत्वेन विज्ञायते इति व्याख्यानं कर्तव्यं न च तस्य कर्तव्यत्वं शक्यते वारयितुं कार्यस्वभावत्वात् अपूर्वं कर्तव्यं न इति कथं वक्तुं शक्यते भवतां मते अपूर्वमेव कार्यं प्रधानं कार्यमेव नः इति किल वदन्ति अपूर्वमेव प्रधानं कार्यं न अपूर्वस्य कर्तव्यत्वं निषिध्यते इति कथं वक्तुं शक्यते अपूर्वमेव प्रधानं कार्यम् अपूर्वं विना अन्यत् कार्यं किम् अस्ति भवतां मते एवञ्च यागकर्तव्यता निषेधार्थं भाष्यम् अङ्गीकृत्य यत् समाधानाय प्रयत्यते कर्तव्यता विषयो हि नियोगः न पुनस्तस्य कर्तव्यतामाह तद् अपार्थकम् अत्र ते एवं व्याख्यानं कुर्वन्ति इदं भाष्यं किं भाष्यं नैव शेनादयः कर्तव्याः विज्ञायन्ते इति भाष्यम् इदं भाष्यं यागस्य कर्तव्यतां निषेधति पुनः वदामि इदं भाष्यं यागस्य कर्तव्यता निषेधं बोधयति न निषेधति नैव शेनादयः कर्तव्याः विज्ञायन्ते यागस्य कर्तव्यत्व निषेधः अनेन वाक्येन उच्यते इति तैः अंगीकृतम् अंगीकृत्य प्रयत्नः कृतः अयं प्रयत्नः यागः कर्तव्यत्वेन प्रतिषिद्धः यागो न कर्तव्यः इत्येव शास्त्रम् अनेन किं ज्ञायते यागः न कर्तव्यश्चेत् यागजन्य अपूर्वं न धर्मः यागः न कर्तव्यः इति शास्त्रं बोधयति चेत् यागजन्य अपूर्वं न धर्मः इति ते व्याचक्षते तत्र वदति तद् अपार्थकं भवति अपूर्वस्य धर्मत्वं भवता अङ्गीकृतम् अपूर्वस्य शेनजन्यस्य धर्मत्वं वारणीयं तर्हि तत् साक्षादेव कर्तुं शक्यते यागः कर्तव्यो न इति किमर्थं वक्तव्यं यदि भाष्यकारः अपूर्वस्य कार्यत्वं नास्ति इति वक्तुम् इच्छति तर्हि यागस्य कार्यत्वं नास्ति इति किमर्थं वदति काम्येष्वपि विधिरेव प्रवर्तकः न फलं प्राभाकरेण उक्तं काम्येषु विधिरेव प्रवर्तकः तत्र वदति काम्येष्वपि विधिरेव प्रवर्तकः फलकामना न प्रवर्तिका फलकामना प्रवर्तिका नाम फलं प्रवर्तकम् इति फलं प्रवर्तकम् इति वक्तव्यम् इदञ्च फलं विध्यधीन उत्पत्तिकं विधिना यागः अनुष्ठीयते चेत् फलं भवति फलेन अयं प्रवर्तते इति कथं फलेन अयं प्रवर्तते इति कथम् एवं वक्तव्यं फलज्ञानेन फलकामनया च प्रवर्तते इति वक्तव्यं साक्षात् फलं न प्रवर्तकं विधिरेव प्रवर्तकः इति विधिस्तु यागाधीन निष्पत्तित्वात् यागम् अनुष्ठापयति इति युक्तं तत्र प्रश्नः विधिः कथं प्रवर्तते प्रवर्तकः
विधिः कथं प्रवर्तकः फलं न प्रवर्तकं चेत् विधिः कथं प्रवर्तकः इति चेत् विधिस्तावत् यागाधीननिष्पत्तिकः यागं कश्चन करोति चेत् विधिः चरितार्थो भवति इत्यर्थः यागेन विधिः निष्पद्यते इति न वक्तव्यं निष्पद्यते नाम विधिः जायते इति नार्थः चरितार्थः इति भवति यागं कश्चन करोति चेत् यागविधिः चरितार्थः अतः यागविधिरेव यागम् अनुष्ठापयति इति वक्तव्यम् अत्र कश्चन प्रश्नः भवति अत्र तत्र पूर्वोत्तर ग्रन्थयोः कश्चन समन्वयः कर्तव्यः यागकर्तव्यता निषेधार्थम् इदं भाष्यम् अङ्गीकृत्य इति आरब्धम् कर्तव्यता विषयो हि नियोगः न पुनः कर्तव्यतामाह इति अस्ति किल तद् अपार्थकम् इत्युक्तम् कथम् अपार्थकम् इति चेत् तत्र फलेच्छातः एव यागे प्रवृत्तिः इति भवता एव उक्तमस्ति फलेच्छातः एव यागे प्रवृत्तिः इति भवतैव पूर्वम् उक्तमस्ति भवानेव वदति नियोगेन प्रवृत्तिर्भवति कर्तव्यता विषयो हि नियोगः न पुनः कर्तव्यतामाह इति भवानेव अपार्थकं वदति भवतां मते अपूर्वं विधिः अपूर्वमेव कार्यं यागस्तु फलेच्छातः भवति इति आरब्धम् इदानीं भवाने वदति कर्तव्यता विषयः नियोगः विधिः न पुनः शेनस्य कर्तव्यतामाह अपार्थकम् इत्युक्ते अर्थान्तरम् इत्यर्थः अपार्थकं नाम तत्र अपार्थकम् इति तु निग्रहस्थाने वर्तते अत्र तु अपार्थकं नाम किं अनन्वितार्थकम् इत्यपि एकं निग्रहस्थानम् अस्ति अपार्थकं नाम विरुद्धार्थकं पूर्वं यद् उक्तं तद्विरुद्धम् इदानीं वदति इत्यर्थः अर्थान्तरम् अर्थान्तरम् अन्यत् पूर्वविरुद्धम् अर्थम् इदानीं वदति पूर्वविरुद्धम् अर्थं भवान् इदानीं वदति पूर्वम् उक्तः अर्थः कः यागस्तु फलेच्छया भवति इति इदानीं कर्तव्यता विषयः नियोगः यागं प्रवर्तयति परन्तु शेनस्थले शेनयागः नियोगेन न प्रवर्त्यते इति उक्तौ विरुद्धं वर्तते इत्यर्थः तदनन्तरम् उक्तं काम्येष्वपि विधिरेव प्रवर्तकः न फलं प्रवर्तकम् इति यदि च विधिः अप्रवर्तकः काम्येषु स्यात् इति कर्तव्यतापि अविधेया स्यात् यदि भवान् काम्येषु विधिः अप्रवर्तकः कामनैव प्रवर्तिका इति वदति तर्हि इति कर्तव्यता अविधेया स्यात् वदामि वा ज्योतिष्टोमयागः भवति ज्योतिष्टोमयागः केन प्रवृत्तः विधिना प्रवृत्तः यदि फलकामनया प्रवृत्तः तर्हि कश्चन स्वर्गम् इच्छति ज्योतिष्टोमयागं करोति अयं ज्योतिष्टोमयागः कर्तव्यश्चेत् इति कर्तव्यता अपेक्षिता किल इति कर्तव्यता कथं लभ्यते चेत् फलतः एव लभ्यते यतः फलम् इच्छति कश्चन पुरुषः ओदनम् इच्छति ओदनार्थं किं कर्तव्यं पाकः कर्तव्यः ओदनम् इच्छन् पुरुषः पाकं करोति चेत् पाकानुकूल इति कर्तव्यतामपि सम्पादयति काष्ठं सम्पादयति अन्यानि यानि वर्तन्ते उपकारकाणि तानि सर्वाण्यपि सम्पादयति एवं किल तर्हि इति कर्तव्यतायाः अपि विधेयत्वं न स्यात् सांगप्रधानसाध्यत्वात् फलस्य फलं हि केवलेन प्रधानेन न भवति सांगप्रधानेन फलं तु साध्यते ततश्च अग्निशोमीय हिंसायाः अपि विध्यभावेन निषेध विषयत्वात् तर्हि किं भवति अग्निशोमीय हिंसा भवति किल अग्निशोमीय हिंसायाः अपि विध्यभावेन विधिर्नास्ति इति कृत्वा निषेध विषयत्वम् आगच्छति भवता किम् उक्तमस्ति काम्यं सर्वमपि इच्छया प्रवृत्ति विषयः भवति इत्युक्तं तर्हि अग्निशोमीय हिंसायाः अपि विधिर्नास्ति इति कृत्वा
निषेधविषयत्वं भवति। शेनवत् निषेधविषयत्वं भवति चेत् ज्योतिष्टोमस्यापि अनर्थत्वापत्तेः। अग्निशोमीय यागः हिंसा अंगं भवति। अग्निशोमीय हिंसा अंगं किल, ज्योतिष्टोमस्य अंगम्। इयं हिंसा निषेधविषयः। निषेधविषयश्चेत् तदङ्गक ज्योतिष्टोम यागः तत्र अनर्थः भविष्यति इति कृत्वा ज्योतिष्टोमोऽपि अनर्थः भवति इति कृत्वा तस्य वारणं कर्तव्यम्। अर्थपदेन वारणं कर्तव्यम्। कोऽर्थः यो निःश्रेयसाय ज्योतिष्टोमादिः इति भाष्यस्य विरोधः। अर्थः श्रेयस्करः। श्रेयस्करः कः इति पृष्टम्। निःश्रेयसाय ज्योतिष्टोमादिः वर्तते किल, स एव श्रेयस्करः इति समाधानम् उक्तम्। इदं समाधानम् अनुपन्नं, यतः ज्योतिष्टोमेऽपि अनर्थः जातः किल। पुनः वदामि, यदि प्रधाने कामनातः प्रवृत्तिः, अंगेष्वपि कामनातः एव प्रवृत्तिर्भवति। अग्रे जैमिनिसूत्रं तद्युक्ते तु फलश्रुतिः तस्मात् सर्वचिकीर्षा। तद्युक्ते अंगयुक्ते तु फलश्रुतिः तस्मात् सर्वचिकीर्षा। अंगयुक्त प्रधाने एव चिकीर्षा भवति। अंगयुक्त प्रधाने एव चिकीर्षा भवति। अंगयुक्त प्रधाने एव चिकीर्षा भवति इति सूत्रकारेण उक्तं। तर्हि किम् आयाति? अग्निशोमीय हिंसा भवति किल। अग्निशोमीय हिंसायां विधिर्नास्ति। हिंसायाम् अंगेपि भवता किम् उक्तं? प्रधाने विधिना प्रवृत्तिर्नास्ति चेदपि अंगेपि विधिना प्रवृत्तिर्नास्ति। अग्निशोमीय हिंसायां विधिना प्रवृत्तिर्नास्ति। तर्हि निषेधविषयत्वं भवति तस्य। तदङ्गकस्य ज्योतिष्टोमस्यापि अनर्थत्वं भवति। अनर्थत्वं भवति इति कृत्वा कोऽर्थः यः निःश्रेयसाय ज्योतिष्टोमादिः इति भाष्यम् अनुपपन्नं स्यात् इति। अस्तु, तत्र इदानीं न हिंस्यादिति वाक्यार्थविचारः क्रियते।